प्रधानमंत्री नरेंद्र मोदी अद्य उत्तरप्रदेशस्य संभल इत्यत्र कल्किधाम मन्दिरस्य आधारशिलां स्थापयेत्। प्रधानमंत्री तत्र एकां जनसभाम् अपि सम्बोधयेत्। चंडीगढ़ इत्यत्र केन्द्रप्रशासनस्य कृषकप्रतिनिधीनां च मिथः वार्ता अभवत्। प्रायः सफला प्रशासनेन द्विदलं समेत्य चतुर्षु सस्येषु 5 वर्षेभ्यः न्यूनतमसमर्थनमूल्याय अविश्वासप्रस्तावः प्रकटितः। तत्रैव कृषकैः परस्परं सहमतेः अनन्तरं निर्णयार्थं सङ्कल्पितम्। संदेशखाली प्रकरणे कोलकातोच्च न्यायालये अद्य कुर्यात् वादश्रवणम्। उच्चतमन्यायालये अपि महिलाशोषण प्रकरणस्य संवीक्षणं पश्चिमबंगालराज्यात् बहिः कारयितुं कृतायां याचिकायां भवेत् वादश्रवणम्। उच्चतमन्यायालये अद्य महत्वपूर्ण प्रकरणगत वादश्रवणेषु स्यात् समेषां दृष्टिः। महाराष्ट्रगत शरद पवार समूह संबद्धया याचिकया सह चंडीगढ़ पौर निर्वाचन प्रकरणे अपि अद्य वादश्रवणम्। गुवाहाटीनगर्याः खेलो इंडिया यूनिवर्सिटी गेम्स इत्यस्य क्रीडायोजनस्य चतुर्थं संस्करणम् अद्य आरभेत। प्रधानमंत्री दृश्यश्रव्यतन्त्रप्रणालिकया सम्बोधयेत् क्रीडकान्। अथ केन्द्रीय खेलमन्त्री अनुराग सिंह ठाकुरः तावत् स्यात् तत्र साक्षात् उपस्थितः। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य उत्तरप्रदेशं प्रति यास्यति। प्रायः 10:30 प्रधानमंत्री तत्र संभल जनपदस्य श्रीकल्किधाम मन्दिरस्य शिलान्यासं करिष्यति। एतस्मिन् अवसरे प्रधानमंत्री श्रीकल्किधाम मन्दिरस्य समादर्शस्वरूपस्य अनावरणमपि करिष्यति। ततः तत्र एकां सभामपि सह सम्बोधयिष्यति। श्रीकल्किधाम मन्दिरस्य निर्माणं श्रीकल्किधाम निर्माणन्यासेन क्रियमाणमस्ति। यदीयाध्यक्षत्वम् आचार्य प्रमोद कृष्णम् इत्यसौ निभालयति। तत्र कार्यक्रमे अनेके साधवः, धर्मगुरवः, अन्ये च गणमान्यजनाः उपस्थिताः भविष्यन्ति। प्रधानमंत्री उत्तरप्रदेशे प्राप्तानां निवेश प्रस्तावानां चतुर्थे क्रमे सम्पूर्णोत्तरप्रदेशार्थं 10 लक्षकोटिरूप्यकमितानां 14,000 परियोजनानां हि प्रारम्भं करिष्यति। परियोजनाः एताः विनिर्माण, नवीकरणीयोर्जा, शिक्षा, खाद्य प्रसंस्करण, मनोरञ्जनावासात् इत्यादिभिः क्षेत्रैः सह सम्बद्धाः सन्ति। तावत् अत्र कार्यक्रमे प्रायः 5,000 प्रतिभागिनः भागं ग्रहीष्यन्ति। येषु अनेके प्रसिद्धाः उद्योगिनः, शीर्ष वैश्विक भारतीय समवायानां प्रतिनिधयः, राजदूताः, उच्चायुक्ताः अथ अन्ये हि विशिष्टाः जनाः सम्मिलिताः भविष्यन्ति। चंडीगढ़ इत्यत्र केन्द्रप्रशासनस्य कृषकप्रतिनिधीनां च मिथः वार्ता प्रायः सफला अभवत् इति कथ्यमानमस्ति। प्रशासनेन द्विदलं समेत्य चतुर्षु सस्येषु 5 वर्षेभ्यः न्यूनतमसमर्थनमूल्याय अविश्वासप्रस्तावः प्रकटितः अस्ति। तत्रैव कृषकाः उक्तवन्तः यत् परस्परं चर्चायाः सहमतेः च अनन्तरं वयं निर्णयं करिष्यामः इति। ह्यः भाजपादलीयस्य राष्ट्रियाधिवेशनस्य द्वितीये दिने भाजपादलाध्यक्षः जेपी नड्डा भव्यराममन्दिरस्य विषये प्रस्तावम् उपास्थापयत्। एष प्रस्तावः पारितः च जातः। प्रधानमंत्री नरेंद्र मोदी अपि प्रस्तावमेतम् अभिनन्दितवान्। ततः गृहमन्त्री अमित शाहः अपरं प्रस्तावं पुनः समुपास्थापयत्। भाजपादलं देशस्य आशा विपक्षस्य च कुण्ठा इति शीर्षकसमन्वितं प्रस्तावं स्थापयन् अमित शाहः कांग्रेस तदीय संयुतिं दृढतया लक्ष्यीकृत्य उक्तवान् यद् एतस्मिन् हि देशे यानि सर्वाणि केन्द्रगत प्रशासनानि आगतानि तानि यथासमयं विकासाय कार्याणि अकुर्वन्, परन्तु प्रत्येकक्षेत्रे प्रत्येकजनस्य समग्र विकासः तु केवलं प्रधानमन्त्रिणः मोदिनः कार्यकालस्य 10 वर्षेषु एव अभवत्। एषु वर्षेषु वस्तुतः बहुवधिकं परिवर्तनं जातं। प्रधानमन्त्रिणा मोदिना देशस्य प्रत्येकजनार्थं प्रथमवारं महत्तमभारतस्य स्वप्नदर्शनपरं साहसं संवर्धितवान्। समग्रता से विचार, हर क्षेत्र का विकास और हर व्यक्ति का विकास करने का काम
केवल और केवल नरेंद्र मोदी जी के 10 साल में हुआ है। नरेंद्र मोदी जी के 10 साल के अंदर देश सुरक्षित हुआ, देश समृद्धि की ओर आगे बढ़ा। 60 करोड़ गरीबों को घर देना, घर में गैस का सिलेंडर देना, पीने का पानी का कनेक्शन देना, बिजली पहुंचाना, शौचालय देना, 5 किलो अनाज गरीब को फ्री ऑफ कॉस्ट मुफ्त में देना और 5 लाख तक का स्वास्थ्य का उसका खर्चा भी सरकार ने उठाया। भाजपादलीयस्य राष्ट्रियाधिवेशनस्य अन्तिमे द्वितीये च दिने भाजपादलस्य राष्ट्रियाध्यक्षेण जेपी नड्डा इत्येतेन भव्यराममन्दिरस्य प्रस्तावः राष्ट्रियाधिवेशने सर्वसम्मत्या पारितः कृतः। जेपी नड्डा इत्यनेन उक्तं यत् देशस्य इतिहासे जनवरी मासस्य 22 दिनाङ्कः अविस्मरणीयः सिद्ध्येत्। रामभक्तेभ्यः एष दिवसः सर्वथा ऐतिहासिकः सिद्धः स्यात् इत्यपि तदीयं कथनम्। 22 जनवरी का दिन करोड़ों राम भक्तों की आकांक्षा व सिद्धि, भारत की आध्यात्मिक चेतना के पुनर्जागरण और महान भारत की यात्रा की शुरुआत का दिन है। प्रभु श्री राम के आशीर्वाद से 22 जनवरी का दिन सभी भारतीयों को दुनिया भर में फैले हुए राम भक्तों के लिए एक पवित्र अवसर बन गया है, जिस कल्पना को अनेक पीढ़ियों ने सैकड़ों वर्षों तक संकल्प की तरह अपने हृदय में संजोए रखा था। उस संकल्प की सिद्धि ऐसे समय में हुई है जब प्रधानमंत्री श्री नरेंद्र मोदी जी के नेतृत्व में राष्ट्र विकसित भारत के लक्ष्यों की प्राप्ति करने की दिशा में अग्रसर है। प्रधानमंत्री नरेंद्र मोदी श्वः उत्तरभारतस्य प्रथमायाः नदीनां स्वरूप संवर्धन पर परियोजनायाः उद्घाटनं करिष्यति। विभिन्नानां परियोजनानाम् असौ शिलान्यासं च तत्र करिष्यति। जम्मूकश्मीरस्य उधमपुर जनपदे देविका नद्याः स्वरूप संवर्धनपरः प्रकल्पः तावत् सम्पन्नतां गतः इति अवधेयास्पदम्। गङ्गानद्याः भगिनीरूपेण मन्यमानायाः देविका नद्याः स्थानीयसमुदायाय अधिकं धार्मिकं महत्त्वमस्ति इति विशेषः। नमामि गङ्गे इत्येतस्मात् अभियानात् प्रेरणाम् आदाय प्रशासनेन 19+200 अब्दे देविका स्वरूप संवर्धन परा परियोजना आरब्धा आसीत्, या केवलं 4 वर्षेषु एव पूरितास्ति जाता। उधमपुर निवासिनः तावत् एतां परियोजनां देविका नद्याः पुनर्जन्म इत्येवं समीक्षन्ते। जनाः वदन्ति यत् एषा परियोजना पर्यावरण स्वरूप संवर्धनाय अथ स्थानीय पर्यटन परोद्योगाय च वैशिष्ट्यमाधत्ते इति। केन्द्रीय मन्त्रिपदासीना प्रतिमा भौमिकः पश्चिम बंगाल प्रशासनं लक्ष्यीकृत्य अवदत् यत् यद्यपि एकमेव सन्देशखाली क्षेत्रम् इति, परन्तु ममता बनर्जी इत्येतया पश्चिम बंगाले सहस्राधिकानि सन्देशखाली क्षेत्राणि सन्ति निर्मितानि। असौ उक्तवती यत् सन्देशखालीगता स्थितिः न सम्यक्, परं हि वयं तत्रत्यैः महिलाजनैः सह स्मः इति। संदेशखाली तो एक है, लेकिन ममता बनर्जी ने हजारों संदेशखाली बना के रखा है और संदेशखाली के माताओं ने हिम्मत करके उनके ऊपर जो उत्पीड़न हो रहा है, उन लोगों को जो अत्याचार हो रहा है, बहुत हिम्मत करके उन लोगों ने पूरा समाज के सामने उसको उजागर किया। उन्होंने न्याय का गुहार लगाया, उनको सेफ्टी देने के लिए गुहार लगाया। उन लोगों का स्थिति ठीक नहीं है। हम भी जब गए थे रामपुर तक, हम लोगों को जाने दिया था, उसके बाद बैरिकेडिंग लगाया। वहां से हम लोगों ने वीडियो कॉलिंग से उन लोगों से बात की। पुलिस ने उन लोगों के ऊपर प्रेशर कर रहा है, उसको जो बात है, उसको जो बात रखा है उसको बदलने के लिए। झारखंडे चंपई सोरेन इत्येतस्य मन्त्रिमण्डलस्य विस्तारेण सह शासनगता दलीय संयुतिः परस्परं कलहायते। चंपई सोरेन इत्येतस्य मन्त्रिमण्डले केचन विधायकाः मन्त्रिपदं न प्राप्तवन्तः इत्येतदर्थं क्रुद्धाः ते 8-10 यावत् स्वयाचनासहिताः कांग्रेसदलस्य विधायकाः शीर्षनेतृत्वं सम्मिलितुं नवदिल्लीं समायाताः सन्ति। झारखण्ड मुक्तिमोर्चा इत्येतस्य दलस्य विधायकः वैजनाथरामः अपि स्वविद्रोहिभावं दर्शयति। सः सूचितवान् यत् यदि सः मन्त्रिपदे न स्थापितः तर्हि तत्पक्षतः किमपि बृहत् करिष्यते इति। अथ नवदिल्लीं प्राप्य झारखण्डस्य मुख्यमन्त्रिणा चंपई सोरेन इत्येतेन उक्तं यत् कांग्रेसदलस्य आन्तरिकः विषयः एषः, अथ झारखण्डे महासंयुतिपरं प्रशासनं न कामपि क्षतिम् एभिः प्रकल्पैः अनुभवति इति।
केन्द्रीय मंत्री अथ भाजपा दलीयः नेता वी मुरलीधरन् इत्यसौ राहुल गान्धिम् आलक्ष्य उक्तवान् यत् राहुल गान्धिः स्वनिर्वाचनक्षेत्रे केवलः पर्यटकः एव। असौ स्वक्षेत्रं मनसा पालयेत्, तत्र आधारभूतचिकित्सा सौविध्यानि अपि विशेषतः सुनिश्चिनुयात् इति। हैदराबादनगरे विकसित भारत संकल्प यात्रायाः कार्यक्रमे सूचना प्रसारण मन्त्रालयस्य सचिवः संजय जाजू इत्यसौ भागं गृहीतवान्। तत्र असौ अनेकैः लाभार्थिभिः सह अपि संवादं साधितवान्। ज्ञातव्यं तथ्यमेतत् यत् एतस्याः यात्रायाः उद्देश्यं जनसमक्षं विविध प्रशासनकार्यक्रमाणाम् अनेकासां योजनानां च विशेषप्रस्तुतीकरणमस्ति। स्वतन्त्रतायाः शतवर्षपूर्तिं मनसि निधाय एकैकस्य भारतीयस्य शक्तिसमृद्ध्यादिभिः संयोजनं स्यात् एतदपि कार्यक्रमान्तर्भूतायाः यात्रायाः उद्देश्यम्। भारत-इंग्लैण्ड-दलयोः मिथः प्रवर्तमानायां निकषस्पर्धायां भारतीयदलेन 34,400 धावनाङ्कैः स्पर्धा जिता। धावनाङ्कानां दृशा एतावता भारतस्य एष जयः सर्वोत्कृष्टः अस्ति। यशस्वी जायसवालः 14,200 धावनाङ्कान् अर्जितवान्। अथ रवीन्द्र जडेजा इत्यसौ शतकं समर्ज्य समग्रतः 7 स्तोभहानिमपि कृतवान्। भद्रपदप्रदर्शनाय जडेजाः क्रीडापुरुषत्वेन उद्घोषितः जातः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।